ब्रह्म पुराणम सप्तदशाधिकद्विशततमोऽध्याय धर्मश्रेष्ठ्य वर्णनम् लोमहर्षण उवाच श्रुत्वैवं यममार्गं ते नरकेषु च यातनां पप्रच्युश्च पुनर्व्यासं संशयं मुनिसत्तमाः मुनय ऊचुः भगवन् सर्वधर्मज्ञ सर्वशास्त्र विशारद मर्त्यस्य ख सहायो वै पिता माता सुतो गुरुः ज्ञाते सम्बन्धे वर्गश्च मित्रवर्गस्तथैव च गृहं शरीरमुत्सृज्य काष्ठलोष्ट समं जनाः गच्छन्त्यमुत्र लोके वै कश्च ताननु गच्छति व्यासोवाच एक प्रसूयते विप्रा एक एव हि नश्यति एकस्तरति दुर्गाणि गच्छत्येकस्तु दुर्गतिम् असहाय पिता माता तथा भ्राता सुतो गुरुः ज्ञाति सम्बन्धे वर्गश्च मित्रवर्गस्तथैव च मृतं शरीरमुत्सृज्य काष्ठलोष्ट समं जनाः मुहूर्त तमिव रोदित्वा ततो यान्ति पराङ्मुखाः मुहूर्तम् इव रोदित्वा ततो यान्ति पराङ्मुखाः तैस्तच्छरीरमुत्सृष्टम् धर्म एकोऽणो गच्छति तस्माद्धर्म सहायश्च सेवितव्यः सदा नृभिः प्राणी धर्म समायुक्तो गच्छेत् स्वर्गगतिं परां तथैव धर्म संयुक्तो नरकं चोपपद्यते तस्मात् पापागतैरर्थैर्नानुरज्येत पण्डितः धर्म एको मनुष्याणां सहाय परिकीर्तितः लोभान् मोहात् अनुक्रोशात् भयाद्वाथ बहुश्रुतः नरकरोत्यकार्याणि परार्थे लोभमोहितः धर्मश्चार्थश्च कामश्च त्रितयं जीवतः फलम् एतत्त्रयमवाप्तव्यम् अधर्मपरिवर्जितम् मुनय ऊचुः श्रुतं भगवतो वाक्यं धर्मयुक्तं परं हितं शरीरनिचयं यातुं बुद्धिर्नोत्र प्रजायते मृतं शरीरं हि नृणां सूक्ष्ममव्यक्ततां गतम् अचक्षुर्विषयं प्राप्तं कथं धर्मोऽणु गच्छति व्यासोवाच पृथिवी वायुराकाशम् आपो ज्योतिर्मनोन्तरम् बुद्धिरात्मा च सहिता धर्मं पश्यन्ति नित्यदा प्राणीनामिह सर्वेषां साक्षिभूताधिवानिशम् एतैश्च सह धर्मो हि तं जीवमनुगच्छति त्वगस्ते मांसं शुक्रं च शोणितं च द्विजोत्तमाः शरीरं वर्जयन्त्येते
जीविते न विवर्जितम् ततो धर्म समायुक्त सजीव सुखमेधते इह लोके परे चैव किं भूय कथयामि वः। मुनय ऊचुः तद्दर्शितं भगवता यथा धर्मोऽनु गच्छति एतत्तु ज्ञातुमिच्छामः कथं रेत प्रवर्तते। व्यास उवाच अन्नमश्नन्ति ये देवाः शरीरस्था द्विजोत्तमाः पृथिवी वायुराकाशम् आपो ज्योतिर्मनस्तथा ततस्तृप्तेषु भो विप्रास्तेषु भूतेषु पञ्चसु मनःषष्ठेषु शुद्धात्मा रेतः सम्पद्यते महत् ततो गर्भ सम्भवति श्लेष्मा स्त्री पुंसयोर्द्विजाः एतद्वत् सर्वमाख्यातम् किं भूय श्रोतुमिच्छत। मुनय ऊचुः आख्यातम् नो भगवता गर्भसञ्जायते यथा यथा जातस्तु पुरुषः प्रपद्यते तदुच्यताम्। व्यास उवाच आसन्नमात्र पुरुषस्थैर्भूतैरभिभूयते विप्रयुक्तस्तु तैर्भूतैः पुनर्यात्य परां गतिम्। स च भूतः समायुक्तः प्राप्नोति जीवमेव हि ततोऽस्य कर्म पश्यन्ते शुभं वा यदि वा शुभम्। देवता पञ्चभूतस्थाः किं भूय श्रोतुमिच्छतः देवता पञ्चभूतस्थाः किं भूय श्रोतुमिच्छतः। मुनय ऊचुः त्वघस्ते मांसमुत्सृज्य तैस्तु भूतैर्विवर्जितः जीवस्स भगवन् क्वस्तः सुखदुःखे समश्नुते। व्यास उवाच जीवः कर्म समायुक्तः शीघ्रं रेत्थः समागतः स्त्रीणां पुष्पं समासाद्य ततःकालेन भूद्विजाः यमस्य पुरुषैक्लेशो यमस्य पुरुषैर्वधः यमस्य पुरुषैक्लेशो यमस्य पुरुषैर्वधः दुःखं संसारचक्रं च नरक्लेशं च विन्दति। इह लोके सतो प्राणी जन्म प्रभृति भूद्विजाः सुकृतं कर्म वै भुङ्क्ते धर्मस्य फलमाश्रितः यदि धर्मं समायुज्य जन्म प्रभृति सेवते ततः स पुरुषो भूत्वा सेवते नित्यदा सुखम्। अतान्तरान्तरं धर्मम् अधर्ममुपसेवते सुखस्यानन्तरं दुःखं सज्जीवोऽप्यधि गच्छति। अधर्मेन समायुक्तो यमस्य विषयं गतः महदुःखं समासाद्य निर्यज्ञोऽन प्रजायते। कर्मणा येन येनेह यस्यां योनो प्रजायते जीवो मोहसमायुक्तस्तन्मे शृणोत साम्प्रतम्। यदेतदुच्यते शास्त्रैः
इतिहासैश्च छन्दसि यमस्य विषयं घोरं मर्त्यलोकं प्रवर्तते इह स्थानानि पुण्यानि देवतुल्यानि भोद्विजाः तिर्यज्ञोऽन्यतिरिक्तानि गतिमन्ति च सर्वशः यमस्य भवने दिव्ये ब्रह्मलोकस्समे गुणैः कर्मभेरणीयतैर्बद्धो जन्तुर्दुःखाण्युपाश्नुते येन येन हि भावेन येन वै कर्मणा गतिम् प्रयाति पुरुषो घोराम् तथा वक्ष्याम् यतः परम् अधीत्य चतुरो वेदान् द्विजो मोह समन्वितः पतितात् प्रतिगृह्यथ करयोणौ प्रजायते खरो जीवति वर्षाणि दश पञ्च च भोद्विजाः खरो मृतो बलिवर्धः सप्त वर्षाणि जीवति बलिवर्धो मृतश्चापि जायते ब्रह्मराक्षसः ब्रह्मरक्षस्तु मासां स्त्रीं तथो जायेत ब्राह्मणः पतितं याजयित्वा तु कृमियोनौ प्रजायते तत्र जीवते वर्षाणि दश पञ्च च भोद्विजाः कृमिभावात् विनिर्मुक्तस्ततो जायेत गर्दभः गर्दभ पञ्चवर्षाणि पञ्चवर्षाणि शूकरः कुक्कुट पञ्चवर्षाणि पञ्चवर्षाणि जम्बुकः श्ववर्षमेकं भवति ततो जायेत मानवः उपाध्यायस्य यः पापं शिष्यः कुर्यात् अबुद्धिमान् सज्जन्मानीह संसारे त्रीनाप्नोति न संशयः प्रक्ष्वा भवति भो विप्रास्ततक्रव्यत्ततक्खरः प्रीत्य च परिक्लिष्टेषु पश्चाज्जायेत ब्राह्मणः मनसापि गुरोर्भार्यां यः शिष्यो याति पापकृत् उदग्रान् प्रैति संसारान् अधर्मे नेह चेतसा श्वयोनौ तु स सम्भूत त्रीणि वर्षाणि जीवति तत्रापि निधनं प्राप्तः कृमियोनौ प्रजायते कृमिभावम् अनुप्राप्तो वर्षमेकं तु जीवति ततस्तु निधनं प्राप्य ब्रह्मयोनौ प्रजायते यदि पुत्र समं शिष्यं गुरुर्हन्याद कारणम् आत्मनकामकारेण सोऽपि हिंस्र प्रजायते पितरं मातरं चैव यस्तु पुत्रो वमन्यते सोऽपि विप्रमृतो जन्तुः पूर्वं जायेत गर्दभः गर्दभत्वं तु सम्प्राप्य दश वर्षाणि जीवति संवत्सरं तु कुम्भीरस्ततो जायेत मानवः पुत्रस्य माता पितरौ यस्य रुष्टावो भावपि गुर्वपध्यानतः सोऽपि मृतो जायेत गर्दभः खरो जीवति मासांश्च दश चापि चतुर्दश बिडालः सप्त मासांस्तु ततो जायेत मानवः
माता पितरा वाक्रोश्य सारिख संप्रजायते ताडयित्वा तोत्तावेव जायते कच्चपो द्विजाः कच्चपो दश वर्षाणि त्रीणि वर्षाणि शल्यकः व्यालो भूत्वा तोषन्मासां स्ततो जायेत मानुषः भर्तृपिण्डमुपाश्निनो राजत्विष्ठानि सेवते सोऽपि मोहः समापन्नो मृतो जायेत वानरः वानरो दश वर्षाणि सप्त वर्षाणि मूषकः श्वाच भूत्वा तु षण्मासांस्ततो जायेत मानवः न्यासापहर्ता तु नरो यमस्य विषयं गतः संसाराणां शतं गत्वा कृमियो न प्रजायते तत्र जीवति वर्षाणि दश पञ्च च भूद्विजाः दुष्कृतस्य क्षयं कृत्वा ततो जायेत मानुषः असूयको नरश्चापि मृतो जायेत शार्ङ्गकः विश्वासहर्ता च नरो मीनो जायेत दुर्मतिः भूत्वा मीनोऽष्टवर्षाणि मृगो जायेत भूद्विजाः मृगस्तु चतुरो मासांस्ततश्छाग प्रजायते छागस्तु निधनं प्राप्य पूर्णे संवत्सरे ततः कीटसंजायते जन्तुस्ततो जायेत मानुषः धान्यान्यवां तिलान् माषान् कुलित्तान् सर्षभांश्चणान् कलायानथ मुद्गांश्च गोधूमानत सीस्तथा सस्यान्यन्यानि हर्ता च मर्त्यो मोहाद चेतनः संजायते मुनिश्रेष्ठा मूषिको निरपत्रपः तत प्रीत्य मुनिश्रेष्ठा मृतो जायेत शूकरः शुकरो जातमात्रस्तु रोगेन म्रियते पुनः श्वाततो जायते मुखः कर्मणा तेन मानवः भूत्वा श्वा पञ्चवर्षाणि ततो जायेत मानवः परदाराभिमर्षं तु कृत्वा जायेत वैवृकः श्वाश्रुगालस्ततो गृध्रो व्यालकङ्को बकस्तथा भ्रातुर्भार्यां तु पापात्मा यो दर्शयति मोहितः पुंस्कोक्किलत्वम् आप्नोति सोऽपि संवत्सरं द्विजाः सखि भार्यां गुरोर्भार्यां राजभार्यां तथैव च प्रदर्शयित्वा कामात्मा मृतो जायेत शूकरः शूकर पञ्चवर्षाणि दश वर्षाणि वैभकः पिपीलिकस्तो मासां स्त्रीन् कीटस्यान्मासमेव च एतानासाद्य संसारान् कृमियो न प्रजायते तत्र जीवति मासांस्तु कृमियो नौ चतुर्दश नरो धर्मक्षयं कृत्वा ततो जायेत मानुषः पूर्वं दत्त्वा तु यक्कन्यां द्वितीये दातुमिच्छति सोऽपि विप्रामृतो जन्तुः कृमियो नौ प्रजायते तत्र जीवति वर्षाणि त्रयोदश द्विजोत्तमाः
अधर्म संजशे मुक्तस्ततो जायेत मानुषः अधर्म संक्षये मुक्तस्ततो जायेत मानुषः देव कार्यम् अकृत्वा तो पितृकार्यम् अथापि वा अनिर्वाप्य पितॄन् देवान् मृतो जायेत वायसः वायस शतवर्षाणि ततो जायेत कुक्कुटः जायते व्यालकश्चापि मासं तस्मात् मानुषः ज्येष्ठं पितृसमं चापि भ्रातरं यो वमन्यते सोऽपि मृत्युम् उपागम्य क्रौञ्चयोनौ प्रजायते क्रौञ्चो जीवति वर्षाणि दश जायेत जीवकः ततो निधनमाप्नोति मानुष्यत्वम् अवाप्नुयात् ततो निधनमाप्नोति मानुषत्वम् अवाप्नुयात् वृषलो ब्रह्मणीं गत्वा कृमियोनो प्रजायते ततः सम्प्राप्य निधनम् जायते शुकर पुनः शुकरो जातमात्रस्तो रोगेन म्रियते द्विजाः श्वाच वै जायते मूढः कर्मणा तेन भूद्विजाः श्वाभूत्वा कृतकर्मासौ जायते मानुषस्ततः तत्रापत्यम् समुत्पाद्य मृतो जायेत मूषिकः कृतघ्नस्तो मृतो विप्रा यमस्य विषयम् गतः यमस्य विषये क्रूरैर्बद्ध प्राप्नोति वेदनाम् दण्डकम् उद्गरम् शूलम् अग्निदण्डम् च दारुणम् असिपत्र वनम् घोरम् वालुकाम् कूटशाल्मलीम् एताश्चान्याश्च बहवो यमस्य विषयम् गताः यातना प्राप्य घोरास्तु ततो याति च भोद्विजाः संसारचक्रमासाद्य कृमियोनो प्रजायते कृमिर्भवति वर्षाणि दश पञ्च च भूद्विजाः ततो गर्भं समासाद्य तत्रैव म्रियते नरः ततो गर्भ शतैर्जन्तुर्बहुश सम्प्रपद्यते संसारान् सुबहून् गत्वा ततस्तिर्यक् प्रजायते ततो दुःखमनुप्राप्य बहुवर्षगणानि वै स पुनर्भव संयुक्तस्ततः कूर्म प्रजायते दधि कृत्वा बकश्चापि प्लवो मत्स्यान् संस्कृतान् चोरयित्वा तु दुर्बुद्धिर्मधुदंश प्रजायते फलं वा मूलकं हृत्वा पूपं वापि पिपीलिकः चोरयित्वा तु निष्पावं जायते फलमूषकः पायसं चोरयित्वा तु तित्तिरत्वमवाप्नुयात् कृत्वा पिष्टमयं पूपं कुम्भोलूक प्रजायते अपोहृत्वा तु दुर्बुद्धिर्वायसो जायते नरः कांस्यं हृत्वा तु दुर्बुद्धिर्हारीतो जायते नरः राजतं भाजनं हृत्वा कपोत्तः सम्प्रजायते कृत्वा तु कञ्चनं भाण्डं कृमियोनौ प्रजायते
पत्रोर्णम चोरयित्वा तु कुरस्त्वं नियच्छति पत्रोर्णम चोरयित्वा तु कुररत्वं नियच्छति कोशकारं ततो हृत्वा नरो जयेत नर्तकः अंशुकं चोरयित्वा तु शुको जयेत मानवः चोरयित्वा दुकूलं तु मृतो हंस प्रजायते क्रौञ्चकार्पासिकं हृत्वा मृतो जायेत मानवः चोरयित्वा नरपट्टं त्वाविकं चैव भोद्विजाः क्षौमं च वस्त्रमाहृत्य शशोजन्तु प्रजायते चूर्णं तु हृत्वा पुरुषो मृतो जायेत बर्हिणः हृत्वा रक्ताणि वस्त्राणि जायते जीव जीवकः वर्णकादींस्तथा गन्धांश्चोरयित्वेह मानवः चुच्चुन्धरित्वमपाप्नोति विप्रलोभपरायणः चुच्चुन्धरित्वम् आप्नोति विप्रलोभपरायणः तत्र जीवति वर्षाणि ततो दश च पञ्च च अधर्मस्य क्षयं कृत्वा ततो जायेत मानवः चोरयित्वा पयश्चापि बलाका सम्प्रजायते यस्तु चोरयते तैलं नरो मोह समन्वितः सोऽपि विप्रमृतो जन्तुस्तैलपायि प्रजायते अशस्त्रं पुरुषं हत्वा सशस्त्र पुरुषाधमः अर्थार्थं यदि वा वैरी मृतो जायेत वैखरः खरो जीवति वर्षे द्वे ततशस्त्रेण वध्यते समृतो मृगयोनौ तु नित्योद्विग्नोऽभिजायते मृगो विध्येत शस्त्रेण गते संवत्सरे ततः हतो मृगस्ततो मीनः सोऽपि जालेन बध्यते मासे चतुर्थे सम्प्राप्ते श्वापदः सम्प्रजायते श्वापदो दश वर्षाणि द्वीपि वर्षाणि पञ्च च ततस्तु निधनं प्राप्तः कालपर्याय चोदितः अधर्मस्य क्षयं कृत्वा मानुषत्वम् अवाप्नुयात् वाद्यं हृत्वा तु पुरुषो लोमश सम्प्रजायते तथापिन्याक सम्मिश्रम् अन्नं यश्चोरयेन्नरः सज्जायते बभ्रुषटो दारुण भूषिको नरः सज्जायते बभ्रुषटो दारुण मूषिको नरः दशन् वै मानुषान्नित्यं पापात्मा सद्विजोत्तमाः घृतं हृत्वा तु दुर्बुद्धिः काको मद्घु प्रजायते मत्स्य मांस मथो हृत्वा काको जायेत मानवः लवणं चोरयित्वा तु चिरिकाक प्रजायते विश्वासेन तु निक्षिप्तं योपनिह्नोति मानवः सगतायोर्नरस्तेन मत्ययोनौ प्रजायते मत्ययोनि मनप्राप्य मृतो जायेत मानुषः मानुषत्वम् अनुप्राप्य क्षीणायुरुपजायते पापाणि तु नरकृत्वा तिर्यग्जायेत भोद्विजाः
न चात्मन प्रमाणं तो धर्मं जानाति किंचन ये पापानि नराकृत्वा निरस्यन्ति व्रतै सदा सुख दुख समायुक्ता व्याधिमन्तो भवन्त्युत असंवीता प्रजायन्ते म्लेच्छाश्चापि न संशयः नरा पाप समाचाराल लोभमोह समन्विताः वर्जयन्ति हि पापाणि जन्म प्रभृति नराः अरोगा रूपवन्तश्च धनिनस्ते भवन्त्युत स्त्रियोप्येतेन कल्पेन कृत्वा पापमवाप्नुयुः एतेषामेव पापानां भार्यात्वमुपयान्ति ताः प्रायेण हरणे दोषाः सर्व एव प्रकीर्तिताः एतद्वै लेशमात्रेण कथितं वो द्विजर्षभाः अपरस्मिन् कथायोगे भूय श्रोष्यथ भो द्विजाः एतन्मया महाभागा ब्रह्मणो वदत पुरा सुरर्षीणां श्रुतं मध्ये पृष्टं चापि यथा तथा मयापि तुभ्यं कात्स्येन यथावदनो वर्णितम् इत्तच्छ्रुत्वा मुनिश्रेष्ठा धर्मे कुरुत मानसम् इत्तच्छ्रुत्वा मुनिश्रेष्ठा धर्मे कुरुत मानसम् इति श्री ब्राह्मे महापुराणे सप्तदशाधिक द्विशततमाध्यायः।